नमो नमः। एषः द्वितीयः भागः प्रयोगस्य। इदानीम् उदङ्गारं कथं निर्मायाम इति पश्यामः। अस्तु, आदौ आपणात् किञ्चित् 100 ग्राम्स् वा अङ्गारं क्रीणीयुः, एवम् अङ्गारं प्राप्यते। प्राप्ताङ्गारम् अत्र निक्षिपाम। अपि च जम्बीरौ आवश्यकौ। अत्र उलूखलमस्ति, अत्र च मुसलमप्यस्ति। किमर्थम् एतत् अङ्गारं चूर्णयितुम् उलूखलमुसलौ आवश्यकौ। परं दहनेन एव उदङ्गारं निर्मायाम। अतः दहनार्थं यद्यद् आवश्यकं तत्परं पश्यामः। अधुना अङ्गारं क्रीत्वा ईदृशेन अङ्गारेण उदङ्गारं न शक्नुयाम निर्मातुम्। अतः आदौ एतत् अत्र किञ्चित् अवकाशं कल्पयामि। ईदृशान् चूर्ण काण्डान् अत्र मुसले क्षिपामि। मुसले क्षिप्त्वा पिनश्मि। एवं पिंशन् पिंशन् एतान् काण्डान् अतिचूर्णं करिष्यामि। अत्र भवताम् उपकारार्थं शीघ्रमेव कृत्वा पुनरागमिष्यामि। अधुना इदानीं मया पिष्ट अङ्गारचूर्णानि अत्र सन्ति। यदि भवतां गृहे ग्रैंडर अस्ति अथवा मिक्सर अस्ति, भवतां पोषकानामपि अनुमतिर् यद्यस्ति तर्ह्येव तदुपयुज्यापि कर्तुं शक्यते। एवं पिष्ट्वा एव उदङ्गारं रचयेम। किमर्थं यथा उक्तं पूर्वं पिष्ट अङ्गारचूर्णेषु अधिकतरः तलाङ्कः भवति, अतः एतेन एव उदङ्गारस्य शक्तिः वृद्ध्यते। अस्तु, इदानीम् एतस्मिन् जलं जम्बीररसं च निक्षिपामः। जम्बीरं सम्यक् निष्पीड्य अन्तर्गतं सर्वमपि रसं निष्कास्य जम्बीरस्य अतिवेदनामपि अश्रुत्वा उदङ्गारस्य बलिहरणमेतत्। एवं जम्बीररसोपि मिश्रितः, जलमपि मिश्रितम्। पश्यन्तु, अत्र बुद्बुदाः दृश्यन्ते। ईक्षध्वं सम्यक् मिश्रयामि। एवं मिश्रणेन किं भवति? एवं मिश्रणेन ये अङ्गारकणास्सन्ति तेषु सुषिरेषु अपि जम्बीररसः विनिवेश्यते। सूक्ष्मेषु रन्ध्रेषु यदा विनिवेश्यते जम्बीररसः, तदानीं तस्य तले नट् अथवा नेगेटिव् चार्ज्
स्थाप्यते यतः एषः जम्बीररसः खरः खरः नाम एसिड् अतः तस्य नट् चार्ज् भवति क्वचित् च जलस्यापि मिश्रणेन एवं साल्वेण्ट् क्रियते अत्र ये ये धूला स्युः तानपि निष्कासयामि एवं सम्यक् मिश्रयित्वा आदिवानिशम् अर्थात् एकं दिनम् एवमेव निवासयेयुः एतदहं झषामि एतत् झषित्वा एकं दिनं पर्यन्तम् एवं स्थापयामि अग्रिमे दिने मिलामः अद्य अग्रिमं दिनमस्ति पश्यामः एवं न कश्चनापि दृश्यमानो मासः अस्ति तथापि अत्र चुल्लिः सज्जिता अस्ति अङ्गारस्य एव चुल्लिः अत्र कञ्चन नारिकेलकोशमपि स्थापयामि अन्तश्च तत्र अङ्गारास्सन्ति एवम् अत्र दहनार्थं स्थापयामि आदौ आदौ डीशल तैलेन क्लिन्नामि इदानीं ज्वालयामि सद्यः ज्वालितं मया अत्र पश्यन्तु सप्तजिह्वा जातवेदाः ज्वलमानोऽस्ति अन्तरपि अस्माभिः क्लेदित तत्र जलाङ्गारमिश्रणं तत्र अस्ति एवं दहेम यावत्पर्यन्तम् अन्तःस्थिता जलजम्बीररसौ वायेतां तावत् ज्वलेम अत्र दहनानन्तरम् एवम् आर्द्रता सर्वापि विनिवर्त्यते शुष्कं भवति सर्वं परमिदानीं पवेमहे अतः एतं पटीरं स्वीकरिष्यामि पटीरे शुष्कम् अङ्गारचूर्णं स्थापयामि पवेच पश्यन्तु एवम् अन्यैरपि पटीरपूतिभिः पटीरपूतिभिः पवित्वा पुनरागमिष्यामि इदानीं मम प्रकोष्ठे स्मः अत्र एवं पवित्वा अङ्गारचूर्णाः उदङ्गारेण परिणतास्सन्ति पश्यन्तु गात्रशः पवितवानहम्
यावत् गात्रं न्यूनतमं भवति तावत् तस्य शक्तिरपि अधिकतमा भवति। एवम् एषः अङ्गारः एव उदङ्गारम् इति कथ्यते। अत्रापि पश्यन्तु, किन्तु ईदृशम् अङ्गारम् उदङ्गारः न भवति, यतः तस्य शक्तिः न्यूना एव। किन्तु एतौ उभौ अपि उदङ्गारमिति कथयितुम् अर्हतः। अग्रिमे भागे उदङ्गारस्य उपयोगाः कथं भवन्ति इति पश्येम। धन्यवादः।